श्रीगुरुभ्यो नमः अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमम् दशकम् अम्बरीशोपाख्यानम्ख्यमनुपुत्र भागजातनाभागनामक नरेन्द्र सुतोम्बरीषः

प्रविततार सहस्त्रधारं सत्वादशी प्रथमथो भवदर्चनार्थं वर्षन् दधौ मधुवने यमुनोपकंठे पत्यासमं सुमनसा महति वितन्वन् पूजान द्विजेषु विसृजन पशु षष्टि कोटिं तत्राथ पारण दिने

प्राप्तो मुनिस्तथ दिव्य दृशा विजानन क्षिप्य क्रुधो तृथ जटो वितान कृत्यांचतामसी कृत्यां धरा भुवनंद हती अग्रेवीक्ष न पदाच कंपे पदभक्तबाधा मभिविक्षा सुदर्शनं ते कृत्यानालं शालाभायन निमन्वधावित धावन नशेश भुवनेशुभियस्पष्यन विषपत्रचक्रमपिते गतवान् विरिंचम कह काल चक्रमतिलघयतीपास्ता शर्वय सच वंदत भूयोन्लयमीत मुनीम तम प्रोचे भवे नुभक्तदासप्च विनयान्तमेव मनम याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना च गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मु चक्रे गते मुनिरदादखिला शिशोऽस्मै शे, शे, त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन्

त्रयस्त्रिंशत्तम दशक समाप्त नारायणाखिल भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते धन्यवाद भगिनी धन्यवाद वेरी नाइस नमस्ते भगिनी नमस्ते भगिनी प्लीज स्टार्ट अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमम् दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभाकनामक नरेन्द्रसुतोम्बरीशः सप्तार्नवावृतमहीदयितोऽपि रेमे त्वत्संगिशु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोस्य भक्त्यैव भक्त्यैव देव न चिराद भृथा प्रसादम् येनास्य याचन मृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्जनार्थम वर्षं दधो मधुवने यमुनोपकंठे पत्न्या समं तुमनसा महती वितन्वन पूजान द्विजे विसृजन पशु षष्टि कोटि तत्राथ पारण दिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तु वृतश्च तृपेण परातिशीलः मन्दन् जगाम नियमान् विधास्यन् राज्ञाथपारणमुहूर्तसमाप्तिखेदात् वारैव मकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशाभिजानन् क्लिप्पेन क्रुद्धो धृते जटो विततान कृत्यां कृत्यां च तामतिधरां भुवनन्दहन्ति agrebhi क्ष्य नृपतिर्ण पदाच्छकंपे त्वद् भक्त वादम अभीक्ष्य सुदर्शनंते कृत्यानलम शलभय मुनिमद्वधाविक्त धावन्नशेष भुवनेषु भिया तपश्य विश्वत्र चक्रमपिते गतवान् विरिचम् कह काल चक्रमति लंघय तीत्य पास्तह शर्वै भवन्तम वंदतैव भूयो भवन निलय मेत्य प्रोचे भवान हम्रुशेननु भक्त दासह

राजा प्रतीक्ष मुनि मेघ तमामनाश्वान संभोज्य साधुतम ऋषि विसृजन प्रसन्नं भुक्त्वा स्वयं त्वयितोपि दृढं रथो भूोत्सायुज्यमापच तमां पवनीश पायाः इति श्रीमन्नारायणिये अंबरीशोपाख्यान नाम त्रयत्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो धन्यवाद भगिनि श्लोक सेकेण्ड् पादन् वर्षन् वर्षन दधौ मधुवने यमुनोपकण्ठे yes. नरियावा दोगिनी बेलते हैं 1 मिनट बाकी है स्नैक सारी बेटी नमस्ते बेटी नमस्ते भगिनी प्लीज स्टार्ट अथ श्रीमन्नारायणीयम त्रयस्त्रिंशत्तमं दशकं अम्बरीशोपक ज्ञानं वैवस्वतकय मनुपुत्र नभागजातनाभाग नामक नरेन्द्रसुतोऽम्बरीशः सप्तानवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना त्वत्प्रीतये सकलमेव वितन्वतोस्य भक्त्यैव देवनचिरादभृताः प्रसादं येनास्य याचन चक्रं भवान् प्रविततार सहस्रधारं सदशी व्रतमथो भवदर्चनात्थं वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजाद्विजेषु सृजन् तत्राथ षष्टिकोटिम् तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं नियमान् विधास्यन् राज्ञाथ पारण राज्ञाथ पारणमुहूर्त समाप्तिख्येता द्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततानकृत्याम् कृत्याञ्च तामसिथरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नपदा च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधा धावन्नशेषभुवनेषु पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमतिलङ्घयतीत्यपास्तःयौ ती स चैयौ स च, च भवन्तमवन्ततैव भूयो भवन् निलयमेत्य भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवान्नह मृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यं याह्यं पदमेव भजेति भूमन् तावत् समेत्य मुनिनास स गृहीतपादः राजापसृत्य भवदस् ौषीत् चक्रे गते मुनिरदा दखिलाशि सोऽस्मै त्वद्भक्तिमागसि घृत्कृतेऽपि कृपान् च शंसन् राजा प्रतीक्ष्य मुनिमेकसमा मनाश्वान् सम्भोज्य साधु तमृषीं विसृज सम्भोज्य तमृषन् प्रसन्नं स्वयं भुक्त्वा, भुक्त्वा स्वयन्त्वयितपि दृढन् रतोऽभूत् सायुज्य मा च स मां पवनेश इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम त्रयस्तिम शततम दशकम् समाप्तं नारायणाखिलगुरो भगवन् नारायणाखिलगुरो भगवन् धन्यवाद भगिनी सेकंड श्लोका थर्ड पदा ये येनस्य याचन मृतेप्य भिरक्षनात्तम रक्षणार्थम महाप्राण

भुक्तवा स्वयं त्वाइ ततोपि द्रदम द्रदम ओके द्रदम ओके है तो डिनो बगैनी भुक्तवा स्वयं त्वाइ रततोपि द्रदम रतो बोध करेक्ट धन्यवाद आप बगैनी धन्यवाद नमस्ते बगैनी नमस्ते बगैनी प्लीज स्टार्ट अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्री त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव देवनचिराद हृत्था प्रसादं येनास्य याचनमृतेभ्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्र ्रधारम् तद्वादशी व्रतमथो भवदर्चनार्थं वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वान् पूजान् विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्यमुनिना भवनं प्रपेदे भोक्तुं व्रतश्च संरपेण परार्तिशीलः जगामयमुनान् नियमान् विधास्यन् राज्ञात्वपारणमुहूर्तसमाप्ति खेदात् वारैव वा पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत्त दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो वितता न कृत्या ्याञ्चतामसि धरां भु भुवनं दहन्तीम् अग्रे विवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्मधावि धावन् खिया स पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चं क ख कालचक्रमतिलङ्घयतीत्यपास्तः स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानः पृषे ननुभक्तदा सह ज्ञानन्तपश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सह गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषि चक्रे गते मुनिरधा दक्षिलाशिशोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृता कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेक समामन्श्वा मन्श्वान् राजा प्रतीक्ष मुनिमेक समामश् समामनाश्वान् सम्भोजसाधुस्तं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च स मां इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम तृतित्रयस्त्रिंशत् दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते धन्यवाद भगिनी थर्ड् श्लोक सेकेण्ड् पाद वर्षन् दद्धौ मधुवने यमुनोपकण्ठे नैन्त् श्लोक फस्ट् पाद

मं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र न भागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवामृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोस्य भक्त्यैव देवनचिरादभृथा प्रसादम् येनास्य याचनमृतेव्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् चत्वादशी व्रतमथो भवदर्शनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् द्विजेषु विसृजन् पशुषष्टिकोटिं पारणदिने भवदर्चनान्ते दुर्वाससास्यमुनिना भवनं प्रपेदिने

प्यं क्रुधोद्धृतजटो वितता न कृत्या कृत्यामसिद्धरां भुवनन्दहन्तीम् अग्रेभिवीक्ष्यनुपदर्णपदा च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते

शर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्यमुनिन्नमन्तम् प्रोचे भवानहमृषे मृषे ननु भक्तदा सह ज्ञानन्तपश्च विनयान्वितमेव मान्यं याख्यम्बरीशपदमेव भजेति भूमन्

राजा प्रतीक्ष्य मुनिमेक समामनाश्वान् सम्भोज्य साधु तमऋषे विसृजन् प्रसन्नं स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते धन्यवाद भगिनि फस्ट् श्लोक थर्ड् पाद

वी स्टार्ट भगिनी उमा भगिनी अनम्यूट भगिनी उमा भगिनी हां नमस्ते भगिनी स्टार्ट हाँ अथ श्रीमन्नारायणीयम त्रयस्त्रिं शतम दशकम वैवस्वताख्य स्वताख्यमनुपुत्रन भाग जातनाभागनामक नरेन्द्र सुंबरीश सर्ण वृतमहीदिपि रेमेषुच मग्नमना सद्रीत सकलमेव वितन्व्य भक् निरादृता प्रसाद येनाचन मृतेप्यरक्षणा चक्रम भवान्वीतारहस्रधारम सद्वादशी व्रतम भवदर्चना पश्य दधौ मधुवने यमुनोपकंठे पत्न्या समं सुमनसा महती वितन्वन पूजान द्विजेषु विसृजन पशु षष्टि कोटिं तत्राथ पारण दिने भवदर्चनान्ते दुर्वास सास्य मुनिना भवनं प्रपेदे भोक्तुव्रतश्च संरपेण परार्तिशीलः मन्दन जगामय यमुनान नियमान विधास्यन राज्ञाथ पारणमुहूर्त समाप्ति खेदात् पारैव पारणमकारी भवत्परेण प्राप्तो मुनिस्तदथ दिव्य दृशाविजानं चिप्यं कृधोद्धृत जटो विदतान कृत्याम्

विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वै स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्यमुनिन्नमन्तम् प्रोचे भवानः मृषे ननुभक्तदासः

मागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामन्नाश्वान् सम्भोज्य साधुतमृषि विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढम् स रतोऽभूत् सायुज्यमाप च इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् ना नमस्ते नारायणाखिलगुरो धन्यवाद भगिनी नमस्ते भगिनि नमस्ते भगिनि अथ श्रीमणीय त्रिश्तम दशकं अंबरीशोपाख्यास्वताख्यमुपुत्रन भाग जागनामक नरेन्द्र सुदुंबरीश सप्तावृत मही दिता तो रे वैजमग्न मना सकलमेव वितन्वतोस्य भक्त्यैव देव नचिराद भृता प्रसादम् एनास्य याचना मृदेभ्यभिरक्षणार्थम् प्रविदतार सहस्रधारम् सद्वादशी व्रतमथो भवदर्शनार्थम वर्षं दधो मधुवने यमुनोपकंठे पत्न्या समं सुमनसा महदी वितन्वन पूजान विजेशु वृसृजन पशु शष्टि कोटिम तत्रार्थ पारन दिने भवदर्शनांते दुर्वास सस्य मुनिना भवनं प्रपेदे भोक्तुव्रदश्च सनुबेन परार्थी शीलह मन्दं जगामय यमुना नियमान विधास्यन राज्ञार्थ पारण मुहूर्त समाप्ति खेदा वारैव वा पारण मकारी भवत्परिण मुनिस्त दिव्य दृशा विषा विजान क्षिप्यन्धो धृतज विदतान कृत्याधराहतीवीक्ष नृपतिर्न पदाश कंपेक्तमीक्ष्य सुदर्शनंते

संभोज्य साधु त्रमृष्यो वृषजन प्रसन्नम भुक्वा स्वयं त्वयि ततोपि धृडं रतो भूत सायुज्यमापच समां पवनेश पायाः इति श्रीमन्नारायणीये

वैवस्वताख्य नाग जादना भागनामा। ना। मानुपुत्रना भाग जात वैवस्वताख्य मनुपुत्र न भाग वैवस्वताख्य मनुपुत्र न भाग जात न भाग नामक नरेन्द्र सुदोम बरीश फिफ्थ श्लोका थर्ड पादा प्राप्तो मुनि दिव्य दृशा विजानन सेकंड वर्ड प्लीज रिपीट प्राप्तो प्राप्तो मुनि तथा तद प्राप्तो मुनिस्तदथ तद द द प्राप्तो मुनि तत तत दिव्य दृशा विजान विजानन हाँ, प्लीज रिपीट वंस सके ओके थर्ड लाइन प्राप्तो, प्राप्तो मुनिस्त तत दिव्य दृशा विजानन हाँ, सिक्स्थ श्लोका सेकंड अग्रे भी भे viewBoxनुबतिर्ण पदाश्च कंपे पदाच नो श इज देयर पदाच पदाच ओनली नो शकारा ओके बेटा चा ओनली च ए भीवीक्षनुपतिर्ण पदाश्च कम्पे पदाच कम्पे नॉट पदाश्च पदाश्च कम्पे प्लीज रिपीट अग्रे भीवीक्ष्य नुबतिर्न पादाश्च कंपे शकारा डजन कम भगिनी पादाच कंपे हाँ दैट प्लीज प्रैक्टिस नाइन्थ श्लोका थर्ड पादा चक्रे गदे मुनिरदा दखिला शिशोस्मै गते भगिनी तकारा गते नॉट दकारा चक्रे गते मुनि रदा दक्खिला शीशोस्मै प्लीज डिफरेंस बिटवीन द त एंड द प्लीज नोट डाउन ऑन प्रैक्टिस धन्यवाद धन्यवाद नमस्ते भगिनी नमस्ते प्लीज स्टार्ट अथ श्रीमन नारायणीयम त्रयस्त्रिम दशकम अंबरीशोपाख्यानम वैवस्वताख्यमनुपुत्र नभागजाता नाभागनामक नरेन्द्र सुतोंबरीशः सप्तर्णवावृत मही दहितो पिरे मे त्वत्संगिषु त्वयि च त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देवनचिरादभृथाः प्रसादम् एनास्य याचन मृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे

मन्दन् जगामयमुनान् नियमान् विधास्यन् प्राग्नाथपारणमुहूर्तसमाप्तिखेदात् द्वारैव वा पारणमकादिभवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो वितता न कृत्याम् कृत्यां शतामसिधरां भुवनं दहन्तीम् अग्रेभिवीक्ष नृपतिर्नपदाच्चकम्पे त्वद्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन् वधावीत् धावन् शेषभुवनेषु पश्यन् विश्वत्र ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वै स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्यमुनिन्नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः नानन्तपश्च विनयान्वितमेव मान्यम् याह्यं वरिश पदमेव भजेति भूमन तावत् समेत्य मुनिना सग्रहीत पादः राजा प्रसृत्य भवद श्रमसावनौशी चक्रे गते मुनि रदा दखिला शिशोस्मय स्वभक्ति मागसि कृतेपि कृपां च राजा प्रतीक्ष मुनिं मुनिमेक समामनाश्वान संभो ज्यसाधु मश्य संभो ज्यसाधु तम्र्षिव विस्रुजन् प्रसन्नम भुख भुख वस्वयं पाइततो पिद्रधं रतो भूत सायुच्यमा पचसमाम पवनेश पायाह इथी श्रीमन अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायण किल गुरो भगवन् नमस्ते नारायणामस्ते धन्यवाद भगिनी फस्ट् श्लोक फस्ट् पाद वख्यमनुपुत्र

ीतये सकलमेव वितन्वते तोस्य भक्त्यैव देवनचिद् चिराधभृता प्रसादम् येनास्य याचन मृतोऽप्यभिक रक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम वर्षं दधौ मधुवने यमनोपकंठे पत्न्या समं समनसा महति वितन्वन् पूज्यं द्विद्य पूज्य पू पूजां द्विजेशु विसर्जन पशु षष्टि कोटिं त्राथ पारण दिने भव दर्शनान्ते दुर्वास सस्य मुनिना भवनं प्रपदे भोक्तुं व्रतस् च स द्रुपेण परतीर्शीलह परा परार्थीशीलह मंदन जगामयमुनां राज्ञाथ पारण मुहूर्त समापि खेदाद वारैव वा पारण मकारि भवत् प्राप्तो मुनिस्तदध दिव्य दृशा चिप्यन क्रुधो द्रत जटो वितान कृत्याम कृत्याम चतामसिधराम आघ्रेवीक्ष नृपतिर्न पदाचकंपे भक्तबाधमीक्ष सुदर्शनंते कृत्यानलं शुल शल मुनिम मुनि धावन्न शेष भुवनेषु भिया पश्यन् विश्वत्र ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वै स भवतम् अव अवन्दतैव भूयो भवन् मुनिन्नमन्तम् प्रोचे भवानः वृषे नना प्रोचे भवानः मृषे ननु भक्तदासः ज्ञानं तपस्य विनयानित्व एवमान्यं यह्यं परिश पदमेव भजेति भूमन्न तावत् समेत्य मुनिनास गृहीत पादः राजा पश्रत

इति श्री मन नारायणिए अंबरीशोपाख्यं नामा त्रयत्रिंशतम इति नारायणः अखिल गुरु भगवन् नमस्ते नारायणः अखिल गुरु भगवन् नमस्ते अंबरीशोपाख्यनं नाम

नमस्ते एंड नाउ थर्ड श्लोका थर्ड पादा पत्न्या समम समनस महती वितन्वन तू मनसा पत्न्या सुमनसा सुमनसा महती वितन्वन

आ ah, ओके okay. यह यमरीष पदमेव भजेति भूमन या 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 ओ दीर्घ यमरीष पदमेव भजेति भूमन 9th श्लोका सेकंड एंड थर्ड पदा सेकंड एंड थर्ड ओके राजा राजा पसृत्य भवत भवतस्त्र मासवनौशी भवदस्त्र मसाव ओके okay, भवतस्त्र चक्रे गते मुनिरदा दखिला शिशोप्स्यई शिशोस्मई

केलिया मैम ओके चक्रे गुनिधा दखिल शिशोस्म टेन्थ हाँ. श्लोक फर्स्ट पद राजा प्रतीक्ष मुनिमेक समान समानश्वान्न हाँ. मुनि मेक समा मनाश्वान

अथ श्रीमन्नारायणीयम तयस्त्रिम शतम दशकम् अंबरीशोपाख्यानम् ज्ञानम् वैवस्वतः मनुपुत्र नभागजाताना भागन नामक नरेन्द्रसुतो अंबरीशः सप्तार्णवावृतमहि त्वयि च मग्नमना सदैवीतये सकलमेव वितन्वतोस्य भक्त्यैव देवनचिरादभृताः प्रसादम् येनास्य याचन चक्रम् भवान् प्रविततारसहस्रधारम् सत्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकंठे पत्न्या समं सुमनसा महति वितन्वन् पूजान् विजेषु विसृजन् पशु षष्टि कोटिम् तत्राथ पारण दिने भवदर्चनान्ते

याहम बरीष पदमे व भजे तिभु मन मुनिना समेत्या मुनि नासागुहि तपादह राजा पसित्या भवदस्त्रम भवदस्त्रम असावनाउषीत चक्रेगते मुनिरा दादा खिला शिशोस मै वदभति

इति श्रीमन्नारायणी ये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते धन्यवाद भगिनी थर्ड् श्लोक सेकेण्ड् पाद वर्षन दधौ मधुवने यमुनोपकंठे फिफ्थ श्लोक फर्स्ट पद राज्ञार्थ पारण मुहूर्त समाप्ति के दात हे हे इज अ महाप्राण भगिनी हे दात हे दात करेक्ट हे दात प्लीज रिसाइट दैट पद राज्ञार्थ पारण

बद् भक्त बाधम अभीवीक्ष सुदर्शनन्ते बा एक्चुअली नाउ यू हैव डिसाइडेड करेक्टली अदरवाइज यू हैव डिसाइडेड एज अ महाप्राण इट इज नॉट महाप्राण इट इज बा बाधम हां ओके नाइंथ श्लोका सेकंड पाद 9थ श्लोका सेकंड पाद हां ओके राजा प्रसृत्य भवदस्त्रमसावनौषीत् धन्यवाद भगिनी